ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षड्षष्टितमः पाठः, षड्षष्टौ वा पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे वयम् अत्वसन्तस्य चाधातोः इति सूत्रमादाय पठन्तः च स्मः। तत्र सूत्रस्य अर्थः कृतः, अर्थः ज्ञातः। अत्वन्तस्य उपधायाः दीर्घः स्यात् धातुभिन्न असन्तस्य सम्बुद्धौ सौपरे। ततः तत्र उक्तं यत् परं नित्यं च नुमं बाधित्वा वचनसामर्थ्यात् आदौ दीर्घः, अर्थात् उगिदजां सर्वनामस्थाने धातोः इत्यनेन यदि नुम् आदौ स्यात् तर्हि अत्वसन्तस्य च धातोः इत्यत्र इत्यनेन दीर्घः न स्यात्। तर्हि अत्वन्तस्य दीर्घकथनं व्यर्थं स्यात्। अतः निरवकाशत्वात् नुमं परमपि नित्यमपि प्रबाध्य प्रकृते उपधादीर्घः एव प्रवर्तते इति। ततः नुम् इत्युक्तं। ततः धीमान् धीमन्तौ धीमन्तः इत्यादीनि रूपाणि च अस्माभिः साधितानि। तदनन्तरं तत्र असम्बुद्धौ परतः एव उपधादीर्घः उक्तः इति कृत्वा सम्बोधने तु न भवति इति चेत् तत्र हे धीमन् इति रूपम् अस्माभिः साधितम्। शसादौ तु महत् शब्दवदेव रूपाणि अन्यानि अपि भवन्ति इत्यपि तत्र दृष्टम्। अन्यानि च रूपाणि अत्र अस्माभिः साधितानि। ततः उक्तं धातोः अपि अत्वन्तस्य दीर्घः, नाम अत्वन्तं यत्र धातुत्वेन उपस्थितं भवति तदन्तस्यापि तत्र दीर्घः भवति। नाम धातुत्वं यदि तेन प्राप्तं भवति एवं खलु। नाम अधातोः इति अत्वन्तेन सह न सम्बध्यते, तत्र असन्तस्य इत्यनेन सह एव सम्बध्यते। ततः तत्र उक्तं यत् अत्वन्तं कथं धातुत्वं प्राप्नुयात्, तथा च पुनः प्रातिपदिकत्वं प्राप्नुयात् अथवा प्राप्नोति। तत्र अस्माभिः दृष्टं यत् गोमन्तम् इच्छति गोमान् इवाचरति वा, गोमान् इव आचरति इति वा, क्यजन्तात् आचारक्विबन्ताद् वा कर्तरि क्विप् इति। तत्र कर्तरि क्विपि सति प्रकृते नाम उपधः दीर्घः भवति। प्रकृते च गोमत् इति यः शब्दः वर्तते सोऽयं शब्दः तत्र नाम तत्र विद्यमानः अत् इति यः भागः सः धातुत्वं भजते। धातोः नाम तस्य तत्र यः क्यच वा क्विप् वा विहितः, क्यचः अस्माभिः सर्वलोपः एव पठितः, क्विपः अपि सर्वलोपः एव दृष्टः।
अतः गोमत् इति धातुत्वं भवति, तस्मात् पुनः कर्तरि क्विप् इति भवति। तर्हि एतादृश अवस्थायामपि गोमत् इत्यस्य तत्र दीर्घः भवत्येव इति। ततः कश्चन विशिष्टः सिद्धान्तः अग्रे अस्माभिः आरब्धः अस्ति। नाम तत्र उक्तं यत् गोमत् शब्दः यः वर्तते, क्यजन्तः आचारकुर्वन्तो वा, तस्य सनाद्यन्ताधातवः इत्यनेन धातुत्वम् उच्यते खलु। तत्र दीर्घविधानानन्तरं, दीर्घः नाम अत्वसन्तस्य च धातोः, उगिर्जां सर्वनामस्थाने अधातोः इत्यनेन कथं नुमागमः कर्तुं शक्यते? यतोहि लक्ष्यमस्ति गोमान्, गोमन्तौ, गोमन्तः धातुत्वपक्षे अपि, नाम धातोः क्विपि सति अपि। यतोहि अधातोः एव उगितः नुम् विधानं क्रियते। केन? तत्र उगिर्जां सर्वनामस्थाने अधातोः इति। प्रकृते गोमत् इति उगिदन्तत्वं तु अस्ति, परन्तु धातोः अत्र उगिदन्तत्वम् अस्ति, नाम धातुत्वं तस्य सम्पन्नं। तदनन्तरम् अस्माभिः अस्य प्रातिपदिकत्वं सम्पादितं। प्रातिपदिकत्वेन च गोमत् इत्यस्य धातुत्वस्य अपायस्तु नास्ति इति अस्माभिः तादृशं निदर्शनं प्रकृतिपदनुकरणं भवति इत्यत्र दृष्टम्। सम्यक् इति चेत् तर्हि तत्र उक्तम् उगिर्जाम् इति सूत्रे अजग्रहणं नियमार्थं भवति। नियमः कः? सः तु ज्ञेयः वर्तते। तं नियमं विज्ञायैव वयं गोमत् सु इत्यवस्थायां गोमत् इत्यत्र उगिदन्तत्वं धातोः वर्तते इति कृत्वा तत्रापि नुमः प्रसक्तिः भवत्येव। तत् नियमं दृष्ट्वा वयं ज्ञास्यामः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्र उक्तं तत्र गोमच्छब्दस्य क्यजन्तस्य आचारकुर्वन्तस्य च सनाद्यन्ताधातवः इति धातुत्वात् कथमस्य उगिर्जाम् इति नुमागमः। अधातोः एव उगितः नुम् विधानात् इत्याशङ्क्य आह। किमाह? उगिर्जाम् इति सूत्रे इति उगितः सर्वनामस्थाने इत्येतावदेव सूत्रम् अस्तु अञ्चतेः उगितत्वादेव सिद्धेः। अतः अजग्रहणम् अतिरिच्यमानं नियमार्थम् इत्यर्थः। नाम अजग्रहणम् अतिरिक्तं सत् अथवा अतिरिच्यमानं सत् अथवा वैयर्थ्यम् आपद्यमानं सत् अत्र कञ्चन नियमं ज्ञापयति इति अर्थः। सः नियमः अस्माभिः ज्ञातव्यः। तस्य नियमस्य ज्ञानानन्तरम् एव गोमत् सु इत्यवस्थायां गोमत् इति यः धातुरपि वर्तते तस्य, नाम धातोः सकाशात् गोमत् इति शब्दसमुदायः यः लब्धः वर्तते, नाम सनाद्यन्तत्वात् तत्रापि नुम् भवितुम् अर्हति अथवा भवति इति अग्रे उच्यमाननियमपठनात् परम् अस्माभिः अयं विषयः स्पष्टीकरिष्यते। सम्यक्। तर्हि तत्र एतावान् विषयः अस्माभिः गते सप्तषष्ठे पाठे पठितः। अधुना तावत् क्षन्तव्यः, गते षड्षष्ठे पाठे अथवा षड्षष्टितमे पाठे पठितः। अधुना तावत् सप्तषष्टितमः पाठः हलन्तपुल्लिङ्गप्रकरणस्य अस्य अस्माकं क्रमे
भवति तत्र आरब्धः। कथयति नियमशरीरमाह नाम किं तत्र नाम अञ्चु इति उगितं वर्तते एव, अतः तत्र तस्य नाम पृथक्तया ग्रहणेन किम् अञ्चतेः तत्र उगितस्सर्वनामस्थाने एतावदेव सूत्रं कर्तुं खलु शक्यते। अञ्चु अपि उगित एव वर्तते। अतः कथयति धातोश्चेदिति मूले पश्यन्तु। धातोश्चेद् उगितकार्यं तर्हि अञ्चतेः एव इति। एवं खलु कथयति धातोश्चेत् उगितः कार्यं स्यात् तर्हि अञ्चतेः एव न तु धात्वन्तरस्य इति नियमार्थम् इति पूर्वेण अन्वयः। नाम पूर्वेण वाक्येन अन्वयः नाम सम्बन्धः। पूर्वं किमुक्तं मूले पूर्वस्मिन् वाक्ये उगितचाम् इति सूत्रे अजग्रहणं नियमार्थं। नाम धातोः चेत् उगितकार्यं तर्हि अञ्चतेः एव। नियमस्य फलमाह तेनेति मूले पश्यन्तु। तेन सृत् ध्वत् इत्यादौ न। एवं खलु तत्र न भविष्यति। अयञ्च निषेधः वर्तते। उगितचां सर्वनामस्थाने अधातोः इति उक्तम्। नाम धातुभिन्नस्य। तर्हि नियमः कः ज्ञातः? धातोः चेत् उगितकार्यं। उगितकार्यं किमपि यदि कस्यचित् धातोः कर्तव्यः अथवा धातुमाश्रित्य कर्तव्यः तर्हि अञ्चतेः एव भवतु। तेन सृत् ध्वत् इत्यादौ न। कथयति अग्रे स्रंसु ध्वंसु गतौ इति उगितौ धातु। सम्यक्। ताभ्यां क्विपि नाम क्विपि यदा परतः भवति अनितां हलोपधायाः क्ङिति इति न लोपे किमवशिष्यते? स्रस् ध्वस्। कथयति सूत्पुत्तौ नाम स्रससु ध्वससु नकारस्य लोपः भवति। हल्ङ्यादिलोपे एवं खलु स्वस् स्रस् स्रस् ध्वस्। कथयति वसु स्रंसु ध्वंसुर्णहान्तः इति दत्वे नाम सकारस्य दकारः भवति। किम् आयातं? स्रद् ध्वद् तदनन्तरं चर्त्वं भवति। स्रत् ध्वत् इति रूपम् इष्टं। सम्यक्। इति रूपद्वयम् इष्टं वर्तते। कथयति उगितः सर्वनामस्थाने इत्युक्ते तु नाम एतावदेव सूत्रं यदि कुर्याम तत्र उगितचां सर्वनामस्थाने अधातोः इत्यत्र अञ्चुग्रहणं न कुर्मः यदि। कथयति अपि च उगितः सर्वनामस्थाने उगितः सर्वनामस्थाने उगितचां सर्वनामस्थाने अधातोः इति यदि न कथयामः तर्हि कथयति उगितः सर्वनामस्थाने इत्युक्ते तु अत्रापि नुं स्यात्। एवं खलु नाम पुनः तत्र सृन्द् अथवा किमेतदुच्यते ध्वन्द् नुं सहितं रूपम् अनिष्टम् अत्र लभ्येत। एवं खलु कथयति कृते तु अजग्रहणे अर्थात् अञ्चुधातोः ग्रहणे कृते तु अजग्रहणे उक्तनियमलाभात् कः नियमः उक्तः? धातोश्चेत् उगितकार्यं तर्हि अञ्चतेः एव। अत्र नुं न भवति इत्यर्थः। नाम स्रत् ध्वत् इत्यादौ नुं न भवति। एवं खलु
कथयति। तर्हि एतावता एव सिद्धे अधातोः इति किमर्थम् इत्यतः आह मानवः। अधातोः इति कुतः पठितं सूत्रे? सर्वनामस्थाने अधातोः, सर्वनामस्थाने च नैव उगितचां सर्वनामस्थाने अधातोः इति कुतः पठितं? तस्य प्रयोजनं किम्? कथयति अधातोरिति द्विती मूले पश्यन्तु। अधातोः इति तु उक्तं खलु मूले। अधातोः इति तु अधातुभूतपूर्वस्य नुमर्थम् इति कथयति व्याख्याता। अधातुः पूर्वं भूतः, अधातुपूर्वभूतः। पूर्वम् अधातुभूतस्यापि नुमर्थम् अधातोः इत्येतदर्थम् इत्यर्थः। नाम पूर्वं धातुः नासीत्, पश्चात् तस्य धातुत्वं सम्पन्नं। यथा गोमतशब्दः, लक्ष्यं तु तदेव अस्ति, आगन्तव्यं तत्रैव अस्ति। गोमतशब्दः मूलतः धातुरूपं न भवति। गावः अस्य सन्ति इत्येतस्मिन् अर्थे मतुप्रत्ययः विधीयते। गो इति शब्दः प्रातिपदिकं भवति, तस्मात् मतुप्रत्ययः यः विधीयते सः तत्र तद्धितप्रत्ययो भवति। एवं खलु। अतः यत् पूर्वं यद्धातुः न भवति, नाम तस्य भूतपूर्वगतिः धातुत्वेन न भवति, परन्तु आचारक्विपं वा कृत्वा ततः क्यचप्रत्ययं वा कृत्वा तस्य धातुत्वं सम्पाद्यते। तत्रापि नुम् इति भवतु, एतदर्थम् अधातोः इति ग्रहणं कृतं। तत्र इत्थम् अर्थः स्वीक्रियते। अधातुः पूर्वं भूतः, अधातुपूर्वभूतः। मूले उक्तायाः पङ्क्तेः कस्याः? अधातोः इति तु अधातुभूतपूर्वस्यापि नुमर्थम्। एवं खलु कथयति। ततश्च उगिदचां सर्वनामस्थाने इत्येकं वाक्यम्। एवं खलु। तत्र अधातोः इत्यभावे अपि अजग्रहणात् अधातोः उगितः इति लाभात् अधातोः उगितः न लोपिनः अञ्चतेश्च नुमागमः स्यादित्यर्थः। एवं खलु। एकं वाक्यं नाम सरलतया बोधयन्नस्ति, पृथक् सूत्रं कृत्वा बोधयन्नस्ति। एवं खलु। पुनः पठामः। ततश्च उगिदचाम सर्वनामस्थाने इत्येकं वाक्यं। तत्र अधातोः इत्यभावेपि, नाम तत्र अधातोः इति नास्ति चेदपि अजग्रहणात् अधातोः उगित इति लाभात्, नाम अजग्रहणं तत्र क्रियते एव। स च अञ्चु इति धातुः वर्तते। अधातोः उगितः इति लाभात् अधातोः उगितः न लोपिनः अञ्चतेः च इत्युक्तं। चकारो तत्र योजितः। नुमागमः स्यात् इत्यर्थः। नाम नुमागमः भवति इति। अग्रे कथयति अधातोः इत्यपरं वाक्यं कथयति उक्तः नुमागमः अभूतपूर्वस्यापि भवति इत्यर्थः। पूर्वं धातुः नासीत्, अधुना धातुत्वं तस्य सम्पन्नम्। एवं खलु। अपि च प्राक्तनः सूत्रार्थः यः लब्धः सः तु अजग्रहणसामर्थ्यात् लब्धः। सूत्रे अजग्रहणं नियमार्थं धातोश्चेत् उगितकार्यं तर्हि अञ्चतेः एव, नान्यस्य। तदेव खलु।
नाम अधातोः इति अभावे अपि तत्र अधातोः इति नास्ति चेदपि अचग्रहणात् नाम अचग्रहणसामर्थ्यात् अधातोः उगितः इति लाभात् उगितसः धातुभूतः न स्यात्। यथा स्रस् स्रंसु ध्वंसु इत्यादिषु यथा विचारः कृतः। अधातोः उगितः न लोपिनः अञ्चतेश्च नाम धातुभिन्नः यः वर्तते उगित्, अपि च नलोपि यः अञ्चुधातुः वर्तते तस्य एव नुमागमः। तेन स्रंसु ध्वंसु इत्यादिषु तु नुमागमः न भवति इति तु एकः सिद्धान्तः, यः लब्धः सः लब्धः। द्वितीयः अधातोः इति यद् अस्ति तत्र अपरं वाक्यं यत् अत्र उच्यमानं वर्तते इति यद् वाक्यान्तरं वर्तते तेन तु भिन्नः एव नियमः आविष्क्रियते। तर्हि तस्य प्रयोजनं कुतः इति प्रश्ने सति इति प्रश्ने सति तत्र प्रयोजनमिदं प्रतिपाद्यते यत् यः नुमागमः उक्तः सः अधातुभूतपूर्वस्यापि भवति इति। नाम पूर्वं धातुत्वं नास्ति, पश्चात् धातुत्वं येन प्राप्तं। गोमान् इत्यादिषु गोमत् शब्दः पूर्वं धातुत्वं न भवति, परन्तु क्यचा वा आचारकुपा वा तस्य धातुत्वं सम्पादयामः, पुनः तस्मात् कर्तरिकुपं कृत्वा प्रातिपदिकत्वं सम्पादयामः। सम्यक् तत्तदर्थानुरोधेन तदेव कथयन्नस्ति। प्रकृते च क्यजाचारक्विवुत्पत्त्यनन्तरं क्यचयः सुपात्मनः क्यचित्यनेन विहितः। आचारक्विप् इति च सर्वप्रातिपदिकेभ्यः क्विब्वा वक्तव्यः इति च यः इष्टः अथवा विहितः कथयति। क्विबुत्पत्त्यनन्तरं नाम क्विप् नाम इति अनयोः द्वयोः उत्पत्तेः अनन्तरं धातुत्वे सत्यपि नाम धातुत्वम् अस्ति चेदपि क्यजाद्युत्पत्तेः पूर्वं क्यजादीनां प्रत्ययानाम् उत्पत्तेः प्राक् अधातुत्वसत्त्वात् नाम तस्य धातुत्वं तु न भवति। क्यचः आचारकुपश्च उत्पत्तेः परमेव सनाद्यन्ताधातवः इत्यनेन धातुत्वं तस्य भवति। कथयति अधातुत्वसत्त्वात् नुम् निर्बाधेत्यर्थः, नाम नुम् भवत्येव। अयं सर्वो विषयः अत्र अधातोः इति ग्रहणेन ज्ञाप्यते। कथयति एतद् वयं स्वयं न कल्पयन्तः स्मः अथवा ग्रन्थकारः स्वपक्षात् न कथयन् अस्ति। तदेव कथयति एतत् सर्वम् उगिदचाम् इति सूत्रे भाष्ये स्पष्टम्। उगिदचां सर्वनामस्थाने धातोः इत्यत्र भाष्ये इदं सर्वमपि तत्र स्पष्टीकृतं वर्तते इति भावः। कथयति अत्र क्यच् पक्षे दीर्घे नुमि अत्र क्यच् पक्षे दीर्घे नुमि च कर्तव्ये क्यचः पक्षे उच्यमानः अस्ति कश्चन विशेषः। एवं खलु तत्र क्यचः सन्दर्भे गोमत् इत्येव सिद्ध्यति खलु, तदनन्तरं यकारलोपः अकारलोपः च कृतः अस्माभिः। एवं किल कथयति अल्लोपो न स्थानिवत् नाम अकारः यः तत्र लोपितः सः स्थानिवद्भावं न प्राप्नोति। वा न वा? यतोहि सः स्थानिवद्भावेन उपस्थितः यदि तर्हि बहवः दोषाः अग्रिमा प्रक्रिया न भविष्यति। गोमत् या गोमत्या इति क्यजन्तं खलु साधितमस्माभिः। तत्र यस्य हलः इत्यनेन यकारस्य लोपः कृतः आसीत्, अतो लोपः इत्यनेन अकारस्यापि लोपः कृतः आसीत्। सः अकारः इदानीं यदि स्थानिवद्भावेन मध्ये आयाति तर्हि सोर्लोपः न स्यात्, संयोगान्तलोपादिकमपि न स्यात्। परन्तु अत्र अयम् अल्लोपः स्थानिवद्भावं न प्राप्नोति। कुतः? दीर्घविधौ तन्निषेधात्। दीर्घविधौ
तत्र परनिमित्तः अजादेशः स्थानिवद्भावं न प्राप्नोति। कुतः? न पदान्तद्विरवचनपरेयलोपस्वरसवर्णानुस्वारदीर्घ जश्चरविधिषु इत्यपि तत्र अस्ति। नाम तत्र निषेधः उक्तः यः सः अस्माभिः पूर्वं पठित एव। अग्रे कथयति क्वौ लुप्तन्न स्थानिवद् इत्युक्तेश्च, नाम क्विपि लुप्ते क्विपि लुप्ते सति च स्थानिवद्भावः न भवति। एवं खलु प्रकृते धातुत्वात् पुनः क्विपः उत्पत्तिः खलु क्रियते। अतः स्थानिवद्भावो न भवति इति भावः। नाम इदं कौलुप्तन्न स्थानिवत् इति वार्तिकमपि अस्माभिः पूर्वं पठितं वर्तते एव। अतः स्थानिवद्भावस्तु अत्र न शङ्क्यः। तेन किमायातं? तेन गोमत् शब्दः तदेव आदौ दीर्घं लभते अत्वसन्तस्य च धातोः, किञ्च तदनन्तरम् उगिदिजां सर्वनामस्थाने इत्यत्र अधातोः इति ग्रहणसामर्थ्यात् भूतपूर्व अधातोः अपि धातुत्वम् अधुना सम्पन्नं वर्तते इति कृत्वा तस्यापि नुं भवितुम् अर्हति इति सिद्धान्तितत्वात् प्रकृते नुमागमः भवत्येव। अतः तदेव गोमान् गोमन्तौ गोमन्तः, हे गोमन् हे गोमन्तौ हे गोमन्तः, एवं खलु व्याख्याता कथयति इत्यादि। ततः द्वितीया गोमन्तं गोमन्तौ गोमतः गोमता गोमद्भ्यां गोमद्भिः गोमते गोमद्भ्यां गोमद्भ्यः गोमतः गोमद्भ्यां गोमद्भ्यः गोमतः गोमतोः गोमतां गोमति गोमतोः गोमत्सु इत्यादीनि अन्यानि रूपाणि अपि अत्र द्रष्टव्यानि। समीचीनं। ततः एवम् अग्रिमः शब्दः इदानीम् अस्माभिः ग्राह्यो वर्तते। गोमच्छब्दविषये तु विचारः यः सम्पन्नः। भवच्छब्दविषये अग्रे उच्यते, तदेव व्याख्याता कथयन्नस्ति। अथ भवच्छब्दे विशेषणाः। कः विशेषः इति चेत् कथयति भातेर्डबतुरिति उणादिसूत्रं मूले उक्तं वर्तते। भातेर्डबतुः व्याख्याता कथयति उणादिसूत्रमेतत् शाकटायनप्रणीतेषु उणादिसूत्रेषु इदं सूत्रं किञ्चन वर्तते। अत्र भातेः इति एकं पदं भवति, पञ्चम्यन्तं तत्पदं। भादीप्तौ इति धातोः ष्टिपानिर्देशः कृतः वर्तते। तदेव कथयन्नस्ति अग्रे भातेः डबतुः स्यादित्यर्थः। डबतुः इति विधीयमानः प्रत्ययः प्रथमान्तञ्च इदं पदम्। सम्यक् कथयति डकारः इति डबतु इत्यत्र यः डकारः वर्तते सः इतसंज्ञकः वर्तते। किमायातम् अवतु कथयति उकारः उच्चारणार्थः। पुनः अयं दोषः अयम् उच्चारणार्थः नास्ति, अयम् इतसंज्ञकः एव अस्ति। पूर्वमपि अयं दोषः इत्येव वक्तव्यं। क्व भवन्तः स्मरेयुः मतुपि, मतुपि अपि उकारः उच्चारणार्थः इति कथयति, तथा नास्ति। अत्र तु यदि मोतिलाल् बनारसिदास् इत्यत्र इति तत्र विद्यमानस्य प्रकाशनं भवतां हस्ते अस्ति यदि, तर्हि तत्र
पादटिप्पण्यां सम्पादकेन साक्षादेव लिखितम् उकारः इत् उगित्वार्थः इति तु उचितम् उच्चारणार्थत्वे उगितत्वाभावान् नुं न स्यात्। एषा एव समस्या अस्माभिः पूर्वं लक्षिता खलु। अतः अयम् अविचिन्त्य चिन्तनम् अकृत्वा टीकाकर्त्रा प्रमादः कृतः वर्तते। साक्षात् वक्तव्यमेव, क्लेशो नास्ति। एतादृशान् प्रमादान् वयमपि कुर्मः। अध्येतॄणां सकाशात् जायन्ते कदाचित्, क्लेशो नास्ति। परन्तु अस्मद्धर्मः यद्वयं तत् परिष्कृत्य गृह्णीयाम इति। भवतु। कथयति डित्वसामर्थ्यात् अभस्यापिटेर्लोपः। एवं खलु। नाम प्रकृते स्वादिषु नान्तर्भवति डवतुः। अस्य अवत् इति अवशिष्यते, अङ्गीकुर्मः। नाम तत्र यचिभम् इत्यस्य प्रवृत्तिः भवितुं नार्हति, यतोहि तस्य निमित्तानि न सन्ति। अत्र अजादित्वम् अस्ति डवतोः, परन्तु स्वादित्वं नास्ति, स्वादु नास्ति। तथापि डित्करणं कृतं, कुतः कृतं? व्यर्थं खलु। अतएव ज्ञायते डित्तुसामर्थ्यात् अभस्यापि टेर्लोपः टेः इत्यनेन सूत्रेण अत्र भवति। तर्हि अभं किम्? अभं वर्तते भा, तत्र टिभागः कः? तत्र टिभागः वर्तते आ, तस्य लोपः भु अवत् मेलनेन भवत् इति सिद्ध्यति। किञ्च भवत् इति यदिदं शब्दस्वरूपं तद् उगिदन्तं वर्तते, यतोहि उगित् प्रत्ययः तस्य अन्ते वर्तते, स च कः? अवतु। तदेव कथयति भवत् इति रूपं, नाम भवत् इति रूपम् इत्थं सिद्ध्यति इति भावः। मूले उक्तं भवान्, भवान् भवन्तौ भवन्तः इति त्रीणि रूपाणि दत्तानि। व्याख्याता तत्र भवान् इत्यत्र कथयन् अस्ति। कथयति भवच्छब्दात् सुः, सम्यक्, भवत् सु। अग्रे कथयति अत्वसन्तस्य च धातोः इति दीर्घः, सम्यक्। भवात् सु उगिरजां सर्वनामस्थाने इति नुम्, यतोहि अयम् उगित् वर्तते। भवानत् सु हल्न्यादिलोपः, भवानत् संयोगान्तलोपश्च इति भावः। नाम तकारस्यापि लोपः भवान् इति लभ्यते। सम्यक्। तर्हि प्रकृते अन्यानि रूपाणि अपि सुकराणि एव। सम्बोधने हे भवन् इति, ततश्च द्विवचने हे भवन्तौ हे भवन्तः इति पूर्वदेवरूपाणि। द्वितीयायां तत्र भवन्तं भवन्तौ भवतः, सम्यक्। शसादिषु परतः नुं न भवति, सर्वनामस्थाने इत्युक्तत्वात्। अस्तु। भवता भवद्भ्यां भवद्भिः भवते भवद्भ्यां भवद्भ्यः भवतः भवद्भ्यां भवद्भ्यः भवतः भवतोः भवतां भवति भवतोः भवत्सु, एवं किल। इति भवच्छब्दस्य रूपाणि सिद्धानि। कश्चन विशेषः अन्योऽपि अत्र उच्यमानः वर्तते। सः कोऽयं विशेषः इति चेत् कथयति शत्रन्तस्य त्विति। मूले पश्यामः। शत्रन्तस्य तु अत्वन्तत्वाभावात् न दीर्घः इति। एवं खलु। तत्र किञ्चित् जागरूकैः भाव्यम्।
तत्र शत्रन्तत्वं कथम् इति चेत् तदेव व्याख्याता कथयति। शत्रन्तस्य नाम शत्रुप्रत्ययान्तस्य निर्माणं कथं कथञ्च तस्य अत्वन्तन्न आयाति। भवत् इति डवतु प्रत्ययान्तस्य तु अत्वन्तम् आयाति, यतोहि तत्र प्रत्यये एव अतु इति श्रूयते। एवं किल शत्रुप्रत्यये तु अतु न श्रूयते, तत्र तत्रापि ऋवर्णस्य इतसंज्ञा क्रियते, अत् इति अवशिष्यते। यद्यपि उभयो डवतुः भवतु वा शत्रु भवतु वा अनयोः अन्ते अत् इति श्रूयते, परन्तु भेदः अस्ति। एकत्र उकारानुबन्धः वर्तते, एकत्र ऋकारानुबन्धः वर्तते। एवं किल दीर्घस्तु अत्वसन्तस्य च धातोः इत्यनेन कर्तव्यश्चेत् अत्वन्तम् अपेक्षितमेव। अत्रन्तस्य नाम शत्रन्तस्य दीर्घः तेन कर्तुं नैव शक्यते। तदेव कथयति अग्रे। लटः प्रथमासमानाधिकरणे इति एकं सूत्रमग्रे पठिष्यते। इति भूधातोः लटः शत्रु आदेशः व्याख्यां पश्यन्तः स्मः। एवं खलु भूधातोः लट् इति प्रत्ययः क्रियते वर्तमाने लट् इत्यनेन, तस्य स्थाने शत्रु इति आदेशो भवति। शत्रु इत्यत्र शकारः इत् कथयति तदेव अग्रे केन लशक्वतद्धिते। ऋकारोऽपि इत् केन उपदेशे जनमासिक इति इत्यनेन कथयति अग्रे। शप् गुणः अवादेशः। एवं खलु कर्तृशप् इत्यनेन शप् भवति। भू अत् कथयति गुणः नाम धातौ यः ऊकारः वर्तते तस्य गुणः केन सार्वधातुकार्धधातुकयोः का स्थितिः भो अत् कथयति अवादेशः ओकारस्य अवादेशः भु अब् अर्थात् संयोज्य कथयामि यदि भव् अत् अग्रे कथयति पररूपं नाम द्वौ अकारौ यौ लब्धौ वर्तेते तयोः अतो गुणे इत्यनेन पररूपं भवति। भव अत् भवति इति रूपम्। एवं खलु कथयति। तस्य अत्वन्तस्य अभावात् नाम अत्वन्तं नास्ति तत्। एवं खलु अत्वसन्तस्य इति दीर्घो न कुतः तत्र उकारानुबन्धग्रहणात् इत्यर्थः। अत्वसन्तस्य च धातुः इत्यत्र अतु यः पठितः तत्र यः उकारः सः अनुबन्धरूपः पठितः वर्तते, स च अत्र नास्ति, सः अनुबन्धः अत्र नास्ति। अत्र तु ऋकारः शकारश्च अनुबन्धभूतः वर्तते। अतः उपधः दीर्घो न भवति, नुं तु भवति उदितजां सर्वनामस्थाने धातोः। अतः तत्र भवन् भवन्तौ भवन्तः इत्येवमेव रूपाणि भवन्ति, न तु भवान् भवन्तौ भवन्तः इत्येवं रूपाणि भवन्ति। सम्यक्। तर्हि कथं रूपाणि भवन् भवन्तौ भवन्तः, हे भवन् हे भवन्तौ हे भवन्तः। सम्यक्। भवन्तं भवन्तौ भवतः भवता भवद्भ्यां भवद्भिः भवते भवद्भ्यां भवद्भ्यः भवतः भवद्भ्यां भवद्भ्यः भवतः भवतोः भवतां भवति भवतोः भवत्सु। प्रथमपुरुषस्य एकवचने एव रूपभेदः दृश्यते, यतोहि सौ परतः एव त्वसन्तस्य च धातुः इति कार्यं करोति। एतेन सर्वेषामपि शत्रुप्रत्ययान्तानां पुल्लिङ्गे रूपाणि भवन्तः अवगच्छन्तु। पठधातोः शत्रुप्रत्ययः पठन् पठन्तौ पठन्तः, लिखधातोः लिखन् लिखन्तौ लिखन्तः, गम् धातोः गच्छन् गच्छन्तौ गच्छन्तः, क्रीडधातोः क्रीडन् क्रीडन्तौ क्रीडन्तः इत्यादीनि रूपाणि सर्वाणि इत्थमेव ज्ञेयानि। अत्वसन्तस्य च धातोः इत्यस्य तत्र प्रवृत्तिः न भवति इति अवधानं कर्तव्यं। तस्य च प्रयोजनं कृदन्तेषु इतोपि भविष्यति। तत्र वयं शत्रुप्रत्ययं पठिष्यामः, तद् सम्बद्धान् सिद्धान्तान् विस्तरेण ज्ञास्यामः। परन्तु शत्रुप्रत्ययान्ताः शब्दाः कथं सिद्ध्यन्ति तद् अत्र नाम तत्र विभक्तिकार्यं किं कथं
तद् अत्र अस्माभिः पठ्यमानं वर्तते। तदेव अग्रे कथयन्नस्ति व्याख्याता। सौनुमि हल्ङ्यादिलोपे संयोगान्तलोपः भवन्तौ इत्यादि तु पूर्ववदेव इति भावः। भवन्तौ इत्यादि रूपाणि तु पूर्वदेव सिद्ध्यन्ति इति। सम्यक्। अग्रे इदानीं भिन्नः कश्चन तकारान्तः शब्दः स्वीक्रियमाणः वर्तते विमर्शाय। अग्रिमशब्दः वर्तते ददत् इति। सम्यक्। इदानीम् अस्य रूपसिद्धिः आदौ नाम मूलतः अत्र का प्रकृतिः, कीदृशी च प्रकृतिः, कः प्रत्ययः, कीदृशः प्रत्ययः, तस्य अर्थः कः इति मूलतः एव अत्र विमर्शः करिष्यते, क्रियमाणः च वर्तते। तत्र कथयति दाधातोः लटः शत्रादेशे शपु इति। नाम दाधातुः यः वर्तते तस्य तस्मात् लट् क्रियते, वर्तमाने लट् दायधातुः इति कथयति। नाम डुदाय दाने इति धातुः प्रसिद्धः, तस्मात् लट् प्रत्ययः लटः शत्रादेशः भवति शप्। एवं खलु। दा शत्रु, दा लट्, लटः शत्रु, दा शत्रु, शत्रु इत्यस्य अत् अवशिष्यते पूर्वोक्तरीत्या। दा अत् विकरणप्रत्ययः आयाति कर्तृशप् इत्यनेन मध्ये। दा अत् कथयति जुहोत्यादिभ्यः श्लुः नाम विकरणस्य शपः श्लुः विधीयते, नाम तस्य लुक् विधीयते। शप् शप् अत्र न तिष्ठति, श्लुः नाम क्षन्तव्यः लुक् इति न, श्लुः नाम लोपः नाम अदर्शनं विधीयते, शप् न तिष्ठति। तर्हि का स्थितिः जायते? दा श्लु अत्। श्लु अर्थात् अदर्शनस्थितिरेव सा। कथयति श्लौ इति द्वित्वम्। एवं खलु। नाम धातोः द्वित्वं, श्लु परतः धातोः द्वित्वं भवति। येन श्लौ इमानि सर्वाणि सूत्राणि अग्रे पठिष्यन्ते। जुहोत्यादिभ्यः श्लुः श्लौ इति। सम्यक्। सद्यः यदि कस्यचित् सूत्रस्य अत्र परिचयः नास्ति तर्हि अवधानेन श्रोतव्यं तेन किं क्रियमाणं वर्तते, अथवा तत्र तत्र गत्वा तस्य सूत्रस्य अर्थः द्रष्टव्यः अधिकस्पष्टतायै। सम्यक्। श्लौ इति द्वित्वम् अर्थात् धातोः द्वित्वं भवति। एवं किल। किमायातं? दादा अत्। कथयति अभ्यासः ह्रस्वः। यदा द्वित्वं क्रियते तर्हि तस्य कृतद्वित्वस्य पूर्वखण्डः अभ्यासः इत्युच्यते, पूर्वोऽभ्यासः इत्यनेन अग्रे पठिष्यते तिङन्तेषु। अभ्यासस्य च ह्रस्वः इत्यनेन सूत्रेण भवति। सूत्रमेव वर्तते ह्रस्वः। तर्हि अत्र दा इति ह्रस्वः वर्तते खलु, तत्र दीर्घः कः? आ। तस्य ह्रस्वः अत्र भवति द दा अत्। सम्यक्। द दा अत् इत्यवस्थायाम् अग्रे कथयति श्नाभ्यस्तयोरातः इत्यपि सूत्रम् अग्रे पठिष्यते। कथयति इत्याल्लोपः, एतेन आ इत्यस्य लोपो भवति। अतः तत्र दा क्षन्तव्यः द द अत् ददत् कथयति ददत् इति रूपं। ततः सुबुत्पत्तिः। एवं खलु। यतोहि शत्रुप्रत्ययः कृतप्रत्ययः वर्तते। लट् इत्यपि स्वयं कृतप्रत्ययः एव वर्तते। तद् अग्रे ज्ञास्यते। लकारोपि अस्ति, परन्तु कृतप्रत्यये अपि तस्य अन्तर्भावः अस्ति। लट् लिट् लुट् एते सर्वेपि कृतसंज्ञकाः प्रत्ययाः वर्तन्ते कृदतिङ् इत्यनेन, यतोहि धातोः अधिकारे पठितः। तिङ्भिन्नाश्च वर्तन्ते। अस्तु। ततः सुबुत्पत्तिः नाम प्रकृते शत्रुप्रत्ययः विहितः, सः कृतप्रत्ययः वर्तते इति कृत्वा कृतद्धितसमासाश्च इत्यनेन प्रातिपदिकत्वं भवति, प्रातिपदिकत्वात् सुबुत्पत्तिः भवति इति भावः।
सम्यक्। ददत्सु इति स्थितिः जायते। अग्रे कथयति उगिदजाम् इति नुमि प्राप्ते। एवं खलु। इदानीम् उगिदजां सर्वनामस्थाने धातोः इत्यस्मै सूत्राय यानि निमित्तानि अपेक्षितानि तानि सर्वाणि वर्तन्ते अत्र, अतः नुं स्यात् वा न वा। नुमः अत्र प्रवृत्तिः स्यात्, परन्तु नुम् अत्र न भवति। निषेधः कश्चन उच्यमानः वर्तते। कथयति इति प्राप्ते नाभ्यस्ताच्छतुः इति तन्निषेधं वक्ष्यन्, नाम तस्य निषेधः अग्रे वक्ष्यते अभ्यस्तसंज्ञामाह। अभ्यस्तसंज्ञा आदौ उच्यमाना वर्तते। यतोहि अत्र नुमः निषेधार्थं नाभ्यस्ताच्छतुः इति सूत्रमपेक्षितम्। तस्मिन् सूत्रे अभ्यस्तसंज्ञकस्य चर्चा कृता वर्तते। तस्य सूत्रस्य अर्थः यदि ज्ञेयः, क्षन्तव्यः, तस्य सूत्रस्य अर्थः यदि ज्ञेयः तर्हि अभ्यस्तपदार्थः कः इति खलु आदौ ज्ञेयम्। तदर्थम् अभ्यस्तपदार्थमेव आदौ परिचाययन्नस्ति ग्रन्थकारः। कथयति उभे अभ्यस्तम् इति सूत्रम्। सम्यक्। सूत्रे तत्र उभे इति प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनान्तम्। अभ्यस्तम् इति तु इत्यपि तत्र प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र प्रथमाविभक्तेः द्विवचनान्तं, नाम द्विवचनं भवति उभे इत्यत्र। अस्तु। उभशब्दविषये सर्वविधोऽपि विशेषः अस्माभिः तत्र अजन्ताधिकारे सर्वनामप्रपञ्चनवेलायां पठितं भवतु। व्याख्याता कथयति एकाचो द्वे प्रथमस्य इत्यतः द्वे इत्यनुवर्तते। पश्यन्तु, षष्ठाध्यायस्य प्रसङ्गः एषः। तत्रापि प्रथमः पादः पञ्चमं च इदं सूत्रं भवति। एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य इति आदौ एव तत्र पठ्यते। एतेषां च विषये विस्तरेण अस्माभिः अग्रे ज्ञास्यते। एवं खलु। कथयति इत्यतः द्वे इत्यनुवर्तते। सम्यक्। कथयति उभे ग्रहणं समुदायप्रतिपत्त्यर्थम् इति। उभे इति ग्रहणं कुतः कृतं? समुदायस्य, नाम यस्य द्वित्वं विहितं वर्तते तत्र द्वित्वात् परं लब्धं खण्डद्वयं, पूर्वखण्डम् उत्तरखण्डं च, तत्खण्डद्वयस्यापि अथवा तत्खण्डद्वयरूपस्यापि समुदायस्य प्रतिपत्त्यर्थं, निश्चयार्थं। कथयति द्वे इत्यनेन च षष्ठाध्यायविहितमेव द्वित्वं विवक्षितम् इति। एवं खलु। तद् उभे अभ्यस्तम् इत्यत्र इत्यस्य सूत्रस्य यः अर्थः उक्तः, षाष्ठद्वित्वप्रकरणे ये द्वे विहिते तेन षष्ठाध्यायविहितमेव द्वित्वं विवक्षितं, नाम द्वित्वं तत्र अन्यत्रापि विहितं वर्तते। एवं खलु। तत्र वयम् अन्ते त्रिपाद्यामपि द्वित्वव्यवस्थां पठामः। अनचि च इति पठितमेव पूर्वं। तन्न अत्र तु षष्ठाध्याये यद् विहितं द्वित्वं वर्तते तदेव द्वित्वम् अत्र विवक्षितं वर्तते इति भावः।
कथयति अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायात्। अनन्तरस्य नाम अव्यवहितस्य। एवं खलु अत्र सविधेव च उक्तं वर्तते किम् एकाचो द्वे प्रथमस्य ततः एव खलु द्वे इत्यनुवर्तते इति उच्यमानं वर्तते। अतः यस्य द्वित्वं कृतं तस्य नाम द्वित्वसमुदायः अत्र गृह्यते। अपि च द्वे इति यत् अनुवृत्त्या आयातं तेन प्रकृते अध्यायान्तरे चर्चितं द्वित्वं न ग्राह्यं। कदाचित् अनचिच इत्यनेन यस्य द्वित्वं कृतं तस्यापि अभ्यस्तसंज्ञा इति तु न शङ्कनीयम्। अन्यथा तत्रापि अभ्यस्ताश्रितानि अभ्यस्ताश्रितानि यानि कार्याणि तानि भवेयुः, तानि स्थलान्तरे अनिष्टानि। अतः द्वित्वं नाम षष्ठाध्याये एकाचो द्वे प्रथमस्य यजादेर्द्वितीयस्य इत्यादिभिः सूत्रैः यद्द्वित्वं लीटितः इत्यादिभिः सूत्रैः किञ्च तत्र तत् द्वित्वप्रकरणं तत्र विस्तरेण पठिष्यते एव अग्रे। तेषामेव ग्रहणं भवति। कुतः अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा नाम अनन्तरस्य नाम समीपस्थस्य एव विधानम् अथवा प्रतिषेधो भवति। प्रकृते समीपस्थ एव वर्तते कः द्वे इति नाम द्वित्वम् इति। कस्य समीपस्थम् उभे अभ्यस्तमिति सूत्रसमीपस्थं नाम अव्यवहितत्वं प्रकृते वर्तते। समीपार्थे तत्र अनन्तरशब्दः प्रयुक्तः। तर्हि प्रकृते नाम षष्ठाध्यायस्थम् इदं सूत्रम्। अतः षष्ठाध्यायस्थम् एव द्वित्वं तत्र नाम आरम्भे एव अस्ति इदमपि सूत्रम् एकाचो द्वे प्रथमस्य इत्यपि तत्रैव अस्ति। यतोहि तथैव वयं द्वे इत्यस्य अनुवर्तनं खलु कुर्मः। एवं खलु। अतः तत्र एवं रीत्या अन्यत्र प्रकरणे विद्यमानं द्वित्वं वयं गृहीतुं न शक्नुमः इति अपि स्पष्टता कृता। तत्र तदेव अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इति परिभाषा अपि अथवा इति परिभाषाख्यः न्यायोपि प्रमाणं भवति। अयं च न्यायः अस्माभिः तत्र पूर्वस्मिन् पूर्वत्र प्रकरणेषु चर्चितः विस्तरेण। तदाह षाष्ठे इत्यादिना मूले सूत्रार्थः अवलोक्यते। षाष्ठद्वित्वप्रकरणे नाम अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायाश्रयणात् अयमर्थः लभ्यते। षाष्ठम् इत्यादिकं सर्वम् अनुवृत्त्या आयाति इति नास्ति। एवं खलु उच्यते षाष्ठद्वित्वप्रकरणे ये द्वे विहिते एवं किल ते उभे समुदिते अभ्यस्तसंज्ञे स्तः। नाम ते समुदिते उभे अपि अभ्यस्तसंज्ञे भवतः इति भावः। अभ्यस्तसंज्ञा तयोः भवति इति द्वयोः द्वित्वानन्तरं यद्भागद्वयम् अथवा यत्खण्डद्वयं लब्धं भवति इति इत्यर्थः। एवं खलु समुदिते इत्युक्तं खलु उभे समुदिते अभ्यस्तसंज्ञे स्तः। तत्र समुदिते इति कुतः उच्यमानं वर्तते इत्यत्र कश्चन विचारः क्रियमाणः अस्ति। समुदिते किम् वस्तुतः कम् इति जातं वर्तते। तत्र किम् इति वक्तव्यं। यदि भवतां टीकायाम् अथवा भवतां पुस्तके इदं सम्यक् अस्ति तर्हि तु क्लेशो नास्ति, परन्तु तत् शुद्धं कर्तव्यं। समुदिते किं न तदेव दलप्रयोजनसन्दर्भे या परिपाटी मूले अस्ति एव अथवा तामेव परिपाटीं व्याख्याता अपि अनुसरति, तदनुसारमत्र कम् इति न युज्यते, किम् इत्येव युज्यते इति भावः अस्ति। कथयति नेनि जत् इत्यत्र प्रत्येकम् अभ्यस्तसंज्ञायां
अभ्यस्तानामादिः इति उदात्तः प्रत्येकं स्यात् इति। सम्यक्। इदानीम् इदं सूत्रं यद् वर्तते, अभ्यस्तानाम् आदिः इत्यस्य सूत्रस्य अर्थः द्रष्टव्यः आदौ। किमुच्यते? अभ्यस्तानाम् अजादौ अनिति लसार्वधातुके परतः आदिः उदात्तः भवति। एवं खलु कौमुद्यामपि तत्र उच्यते अनित्यजादौ लसार्वधातुके परतः अभ्यस्तानाम् आदिः उदात्तः, नाम आद्युदात्तत्वम् एतेन उच्यते। एवं खलु। तर्हि किम् अत्र पश्यन्तु, नेनिजत् इत्यत्र प्रत्येकम् अभ्यस्तसंज्ञायां प्रत्येकम् अत्र अभ्यस्तसंज्ञा स्यात्। नेनिजत् इत्यत्र पश्यन्तु, नि नि इत्यस्य द्वित्वं कृतं वर्तते। एवं खलु। तर्हि अभ्यस्तानामादिः इति उदात्तः प्रत्येकं स्यात्, नाम प्रत्येकं तत्र आद्युदात्तत्वं स्यात्, तत्तु नापेक्षितम्। तत्र अभ्यस्तानामादिः नाम अभ्यस्तसंज्ञकः यः वर्तते तस्य आदिः यः तस्यैव द्वित्वं स्यात्। यदि यस्य द्वित्वं कृतं वर्तते तस्य प्रत्येकम् अभ्यस्तसंज्ञा स्यात्, तर्हि प्रत्येकं तत्र आद्युदात्तत्वं प्राप्नुयात्, उदात्तत्वं प्राप्नुयात्, यच्च नापेक्षितम्। एवं किल। नेनिजत् इति च क्रियापदं वर्तते। णिजिर् अत्र धातुः शुद्ध्यर्थकः भवति। तदेव णिज् धातोः निज् इति अवशिष्यते, तस्य निज् एवं रीत्या द्वित्वं क्रियते। हलादिशेषः भवति नि निज्, अभ्यासगुणः भवति ने निज्। यङ्लुङन्तः प्रयोगः एषः इति भाति, अग्रे द्रष्टव्यम्, अग्रे वयं पठिष्यामः विस्तरेण। अत्र मुख्यः विचारः वर्तते, नाम धातोः द्वित्वं कृतं वर्तते। विस्तरेण तु क्रियापदस्य रूपसिद्धिम् अग्रिमप्रकरणेषु पठिष्यामः। प्रकृते यः विचारः प्रचलति तं विचारमादाय पश्यामः। अत्र निज निज इत्यस्य द्वित्वं क्रियते, एवं खलु। अभ्यासकार्यं क्रियते। अभ्यासः निज् इति प्राक्तनः खण्डः वर्तते, नाम प्रथमः खण्डः निज् इति वर्तते, तस्य नि इति अवशिष्यते, हलादिशेषः, तस्य गुणः भवति, गुणो यङ्लुकोः। ने निज्। तर्हि अत्र नाम समुदिते इति ग्रहणं यदि न क्रियेत तर्हि तु पृथक् पृथक्, द्वित्वे पूर्वखण्डः यः अस्ति तस्यापि अभ्यस्तसंज्ञा स्यात्, परतः यः अपरः खण्डः वर्तते तस्यापि अभ्यस्तसंज्ञा पृथक् पृथक् स्यात्। पृथक् पृथक् चेत् तर्हि अभ्यस्तानामादिः इति उभयोः अपि उदात्तत्वं स्यात्, तन्नापेक्षितम्। अभ्यस्तश्चेत् नाम खण्डद्वयसहितोऽपि नाम समुदितं यद्द्वित्वं वर्तते तस्य समग्रस्य समुदायस्य द्वित्वे सति तु नेनि इत्यत्र नकारोत्तरवर्तीयः एकारः तस्य एव उदात्तत्वं भवति, न तु नि इत्यत्र विद्यमानस्य इकारस्यापि उदात्तत्वं भवति। अतः समुदिते इत्युच्यते। अयञ्च अर्थः उभे इति ग्रहणसामर्थ्यादायाति। समीचीनम् इति कश्चन विशेषः उक्तः। सम्यक्। अधुना अभ्यस्तसंज्ञा अस्माभिः ज्ञाता। इतः परम् अभ्यस्ताश्रितं कार्यम् अस्माभिः कर्तव्यं वर्तते। वयं नुमः निवारणाय नाम ददतौ ददतः इत्यादिषु प्रयोगेषु नुमः निवारणाय वयं एताम् अभ्यस्तसंज्ञाम् अत्र पठितवन्तः स्मः। यद्यपि विस्तरेण अस्याः प्रयोजनं तु तिङन्तपठनवेलायां लप्स्यते, अत्रापि अस्ति, परन्तु इतोपि प्रयोजनं तत्र लप्स्यते। अद्यतनपाठम् अत्रैव उपसंहरामः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्य अस्माकं क्रमे
सप्तषष्टितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।